शुभं जावानो विनते कुजर्मयः अग्निहा मनवः सूरचक्षुषु विश्वेनो देवा अवसादमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्ट्वांसस्तनूभिर्यसे महिदेवहितं जरायुः शतमिन्नो शरदो मनन्ति देवा यत्रा न सदाधरसन्तरो नाम पित्रासो यत्र पितरो भवन्ति मानो मध्यारीरिपतायुगन्तो अदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो वयनः पशुभ्यः सुशान्तिर्भवतु। ओम शांति शांति शांति। कृष्ण कन्हैया